उत्सीदेयुहु उत्सीदेयुहु इमे, इमे लोका लो कर्म, कर्म।, कर्म चेत, चेत।, चेत। आहम। अहम संकरस्या। च। कर्ता कर्ता श्याम श्याम उपहन्याम उपहन्याम इमाहा इमाहा प्रजाहा प्रजाहा उत्सी देयुरी में लोका उत्सी देयुरी में लोका न कुर्याम कर्म चेदहम न कुर्यां कर्म चेदहम् शङ्करस्य च कर्ता स्याम् शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः शङ्करस्य च कर्तास्याम् उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् सङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोका नकुर्याम कर्म चेदहम संकरस्य च कर्तास्याम उपहन्यामि माफ प्रजाह If I cease to perform prescribed actions, all these worlds would perish. I would be responsible for the pandemonium that would prevail and would thereby Destroy ದ ಪೀಸ್ ಆಫ್ the human ರೇಸ್ ನಾನು ನಿಗದಿತ ಕರ್ಮಗಳನ್ನು ಮಾಡುವುದನ್ನು ನಿಲ್ಲಿಸಿದರೆ ಈ ಎಲ್ಲಾ ಲೋಕಗಳು ನಾಶವಾಗುತ್ತವೆ ಆಗ ಉಂಟಾಗುವ ಕೋಲಾಹಲಕ್ಕೆ ನಾನೇ ಕಾರಣನಾಗಿರುತ್ತೇನೆ ಮತ್ತು ಆ ಮೂಲಕ ಮಾನವ ಜನಾಂಗದ ಶಾಂತಿಯನ್ನು ನಾಶ ಮಾಡುತ್ತೇನೆ सक्तः सक्तः कर्मणि कर्मणि अविद्वाम् सः अविद्वाम् सः यथा यथा कुर्वन्ति कुर्वन्ति भारत भारत कुर्यात कुर्यात विद्वान विद्वान तथा तथा असक्तः असक्तः चिकीर्षुः चिकीर्षुः लोक लोकसङ्ग्रहम् सङ्ग्रहम् सक्ताः कर्मण्यविद्वांसो सक्ता कर्मण्य कर्मण्यविद्वांसो यथा कुर्वन्ति भारत यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् चिकीर्षुर्लोकसङ्ग्रहम् सक्ताः कर्मण्य यथा कुर्वन्ति भारत सक् कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् कुर्याद् सक्तः चिकीर्षुर्लोकसङ्ग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस सक्तः चिकीर्षुर्लोकसङ्ग्रहम् सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा अज्ञानी अटैचमें ಫಲಿತಾಂಶಗಳ ಮೇಲಿನ ಆಸಕ್ತಿಯಿಂದ ತಮ್ಮ ಕರ್ತವ್ಯಗಳನ್ನು ನಿರ್ವಹಿಸುವಂತೆ ಜನರನ್ನು ಸರಿಯಾದ ಮಾರ್ಗದಲ್ಲಿ ಕೊಂಡೊಯ್ಯುವ ಸಲುವಾಗಿ ಜ್ಞಾನಿಯು ಫಲಾಸಕ್ತಿಯಿಲ್ಲದೆ ವರ್ತಿಸಬೇಕು बुद्धि बुद्धि भेदम भेद जनए जनए कर्म, कर्म जोशयेत, जोशयेत, सर्व, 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 कर्माणि कर्माणि विद्वान विद्वान युक्तः युक्तः समाचरन् समाचरन् न बुद्धि बुद्धिभेदम् जनयेत न बुद्धि जनयेत बुद्धिभेदम् जनयेत् अज्ञानाम् कर्मसङ्गिनाम् अज्ञानाम् कर्मसङ्गिनाम् जोषयेत् सर्वकर्माणि जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् विद्वान् युक्तः समाचरन् न बुद्धिभेदम् जनयेत् अज्ञानाम् कर्मसङ्गीनाम् न बुद्धिभेदम् जनयेत् अज्ञानां कर्म सङ्गीनाम् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः Samacharan. The wise should not create discord in the intellects of ignorant people who are attached to fruitive actions by inducing them to stop work. Rather, by performing their duties in an enlightened manner, they should inspire the ignorant also to do their prescribed duties. ಫಲಪ್ರದ ಕರ್ಮಗಳಲ್ಲಿ ಆಸಕ್ತರಾಗಿರುವ ಅಜ್ಞಾನಿಗಳ ಬುದ್ಧಿಯಲ್ಲಿ ಕೆಲಸ ನಿಲ್ಲಿಸುವಂತೆ ಪ್ರೇರೇಪಿಸಿ ಅವರ ಬುದ್ಧಿಯಲ್ಲಿ ಭಿನ್ನಾಭಿಪ್ರಾಯವನ್ನು ಸೃಷ್ಟಿಸಬಾರದು ಬದಲಾಗಿ ತಮ್ಮ ಕರ್ತವ್ಯಗಳನ್ನು ಪ್ರಬುದ್ಧ ರೀತಿಯಲ್ಲಿ ನಿರ್ವಹಿಸುವ ಮೂಲಕ ಅಜ್ಞಾನಿಗಳಿಗೂ ತಮ್ಮ ನಿಗದಿತ ಕರ್ತವ್ಯಗಳನ್ನು ಮಾಡಲು pre